परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी ध्यायं प्रकटनित्यं दुर्गनामाशताष्टकं नासाध्यं विद्यते देवी तेषु लोकेषु पार्वती धनधान्यं सुतं जायं भयध्वस्ति नैव च चतुर्वर्गे सन्ति लभन्ति च शाश्वतं कुमारीं पूजयित्वा तु दत्ता देवी सुरेश्वरी धारितया भक्त्या परिणाम शतस्तुतं तस्य सिद्धिर्भवेद्देवी सर्वैः सुरवरैरपि राजनन्दास्तं यान्ति राज्यश्रियमाप्न्या गुरुचरालक्तकुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्यतन्त्रविधिना विधिज्ञां भवेत् सदा धारेत पुराणे भूमावश्यानि सामग्रे चन्द्रे शतविंशङ्गते विलिख्य प्रकटेस्ततु सा भवेदे सम्पदा इति श्री विश्वसार चन्द्रसिद्धुदाष्टशतनामशतं श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिकाय श्री इष्टदेवी शंकर तारातारिणी करचमळे समर्पयामि निवेदयामि नमस्करोमि। जय जयकार करो माँ।